प्रार्थनां करोति। या कुन्तेन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अधुना वयं श्रीमद्भगवद्गीतायाः पारायणं कुर्मः। अनन्या भगिनी पारायणं करिष्यति, श्रेया भगिनी अनुवदिष्यति। वयं सर्वेपि म्यूट् मध्ये भूत्वा अनुवदामः। अनन्या भगिनी कृपया अनम्यूट करोतु। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। सांख्ययोगः। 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 यावानर्थ उदपाने। यावानर्थ उदपाने। यावानर्थ उदपाने। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु। तावान् सर्वेषु वेदेषु। तावान् सर्वेषु वेदेषु। ब्राह्मणस्य विजानतः। ब्राह्मणस्य विजानतः। ब्राह्मणस्य विजानतः। कर्मण्यधिकारस्ते।
कर्मण्येवाधिकारस्ते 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 मा फलेषु कदाचन मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा कर्मफलहेतुर्भूर् मा कर्मफलहेतुर्भूर् मा ते सङ्गोऽस्त्वकर्मणि मा ते सङ्गोऽस्त्वकर्मणि मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि योगस्थः कुरु कर्माणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सङ्गं त्यक्त्वा धनञ्जय सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा सिद्ध्यसिद्ध्योः समो भूत्वा सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते समत्वं योग उच्यते समत्वं योग उच्यते दूरेण ह्यवरं कर्म दूरेण ह्यवरं कर्म दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धियोगात् धनञ्जय बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ बुद्धौ शरणमन्विच्छ बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः कृपणाः फलहेतवः कृपणाः फलहेतवः बुद्धियुक्तो जहातीह बुद्धियुक्तो जहातीह बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते उभे सुकृतदुष्कृते उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व तस्माद्योगाय उज्जस्व तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् योगः कर्मसु कौशलम् योगः कर्मसु कौशलम् अधुना वयं श्रीमद्भगवद्गीतायाः प्रवचनं शृण्मः। तदर्थम् अहं संस्कृतभारत्याः दक्षिणक्षेत्रस्य सङ्घटनमन्त्रिणं श्रीमन्तं श्रीराममहोदयं प्रार्थये। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। वयं द्वितीयाध्यायस्य 18 श्लोकं पठामः। अहं वदामि, श्रीधर महोदय अनुवदति।
अन्तवन्त इमे देहाः अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत तस्माद्युध्यस्व भारत पुनरेकवारमपि अन्तवन्त इमे देहाः अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत तस्माद्युध्यस्व भारत अन्तवन्तः इमे देहाः नित्यस्य उक्ताः शरीरिणः अनाशिनः अप्रमेयस्य तस्मात् युध्यस्व भारत इति पदच्छेदः अस्ति। पूर्वतनश्लोकः अविनाशी इति आरब्धः। अविनाशी तु तद्विद्धि इति अस्ति। एषः श्लोकः अन्तवन्तः इति आरब्धः। उभयमपि विरुद्धार्थकम्। अविनाशी इत्युक्ते नाशरहितम्, अन्तवन्तः इत्युक्ते नाशयुक्ताः इत्यर्थः। समाप्यमानम्। किम् अविनाशी इत्युक्तम्? अहम् अविनाशी। अन्तवान् कः? अत्र अन्तवन्तः इति बहुवचनम्। अन्तवान् कः? इदम् अन्तवान्। अहम् अविनाशी, इदं पदार्थः अन्तवान्। इदम् इत्युक्ते सुषुप्तौ यत् तमः अस्ति, अव्यक्तम् इति वयं गीतायाम् अग्रे पठिष्यामः। यां स्थितिं भगवान् कृष्णः अव्यक्तस्थितिः इति वदति, तमो मण्डलं, ततः आरभ्य जडशरीरपर्यन्तं विद्यमानं सर्वम् इदं, तदेव इदं पदवाच्यम्। ईशावास्योपनिषत् भाष्ये शङ्कराचार्यः वदति, ईशावास्यम् इदम् इति कथनसमये अव्यक्तात् देहपर्यन्तम् इदम् अनात्मा। अव्यक्ततः आरभ्य इत्युक्ते विद्यमानात् तस्मात् तमसः आरभ्य जडशरीरपर्यन्तं सर्वमपि इदं पदेन उच्यते। अविनाशी तत्, एतत् सर्वम् इदं दृश्यम्, एतस्य सर्वस्य द्रष्टा अहम्। सुषुप्तौ अन्धकारः अपि सूक्ष्मदशायां दर्शनं। दृक् दृश्य भेदः विद्यते इव भाति, अंधकारे लीनमिव। सुषुप्तौ अंधकारेपि तमोमयी अवस्था एव। अतः ततः आरभ्य जडदेहपर्यन्तं सर्वम् इदं पदवाच्यम्। भगवान् वदति, एते सर्वे देहाः अन्तवन्तः। के इमे देहाः? एते देहाः, एतत् शरीरम्, एवमेव सूक्ष्मशरीरं, कारणशरीरम्, एतत् सर्वं समाप्यते, समाप्तिं गच्छति। सूक्ष्मशरीरं मोक्षे समाप्यते, कारणशरीरमपि मोक्षे समाप्तिं गच्छति। स्थूलशरीरं प्रत्येकं जन्मनि समाप्तं भवति। सम्यक् वक्तव्यं चेत् प्रतिक्षणं समाप्यमानम् एव अस्ति स्थूलशरीरं, किल? वयं म्रियमाणाः एव स्मः। शैशवे यत् शरीरं तत् शरीरं कौमारे नास्ति, कौमारे यत् शरीरं तत् शरीरं यौवने नास्ति, यौवने यत् शरीरमासीत् तत् शरीरं वार्धके नास्ति, वार्धकस्य शरीरं
अग्नौ समाप्तिं गच्छति। सर्वे देहाः अन्तवन्तः। अतः अत्र एकत्वं यदस्ति जातिं सूचयति। सामान्यतया बहुत्वं व्यक्तिं सूचयति। देहः इत्युक्ते जातिः, देहाः इत्युक्ते व्यक्तयः, बहुवचनं। बहुवचनं किं सूचयति? स्थूलशरीरं, सूक्ष्मशरीरं, कारणशरीरम् इति एतत् सर्वं स्वीकरणीयम्। एते देहाः त्रयः अन्तवन्तः इति तात्पर्यम्। अन्तः अस्ति इति अन्तवान्, समाप्तियुक्तः। वस्तुतया अध्यात्मशास्त्रे बहु मुख्यमस्ति एकं सोपानं वैराग्यम् इति। वैराग्यं प्राप्तुमेव एतत् सर्वमपि भगवता उच्यमानमस्ति। अस्माकं साधनायाः प्रमुखतया अपेक्षितः गुणः वैराग्यम्। इदानीन्तन स्पिरिचुवल् फील्ड् मध्ये अत्यन्तं न्यूनम् इत्युक्तेपि एतद् वैराग्यमेव। स्पिरिचुवालिटी अपि इदानीं बहुत्र बहु पाश् एव अस्ति। अतः शरीरेण सह वैराग्यं स्यात्। शरीरम् अहं न इति ज्ञात्वा स्वरूपे रमणार्थं भगवान् वदति एते देहाः अन्तवन्तः। किन्तु एते देहाः कस्य? नित्यस्य, नित्यस्योक्ता शरीरेण। एते देहाः नित्यस्य शरीरिणः। शरीरं कस्य? शरीरिणः। शरीरी आत्मा भगवान्। शरीरी भगवान् इति जानीमः चेत् वस्तुतः एतद् एटिट्यूड् एव महान् अनुग्रहः भवति। देहः अहं न, देहः मम न, देहः मन्निमित्तं न। अहम् इत्येव परिवर्त्य यथार्थस्य अहम् इत्यस्य स्वरूपम् ईश्वरः इति भावयामः चेत् भक्तिमार्गे तदेव भगवान् अग्रे वक्ष्यति। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते, क्षेत्रज्ञं चापि मां विद्धि इति भगवान् अग्रे वक्ष्यति। क्षेत्रज्ञः भगवान् इत्यतः शरीरं भगवतः, एतत् शरीरं भगवतः कार्याय, एतत् शरीरं भगवतः निमित्तम्, एतत् शरीरं भगवतः उपकरणम् इति धरामः चेत् शरीरेण सह विद्यमानः सः ममताभावः विनश्यति। भगवतः हस्ते अहम् एकं यन्त्रं। रामकृष्णपरमहंसः सर्वदा वदति, अम्बा अहं यन्त्रं भवती यन्त्री, अमी यन्त्र तुमी यन्त्री इति वदति। अहं दासः, अम्बा एव यजमानी अस्ति। अहं भक्तः, अम्बा एव भगवती अस्ति। अम्बा यथा नियन्त्रयति तथा अहं चलामि, अम्बा यथा प्रेरयति तथा अहं वदामि इति काळीदेव्याः प्रार्थनां करोति सर्वदा। स एव तस्य भावः। मातुः हस्ते विद्यमानः शिशुः इव। अम्बा यथा चिन्तनार्थं मां प्रेरयति तथा अहं चिन्तयामि। मम किमपि स्वातन्त्र्यं नास्ति। वस्तुतया एतदेव स्वातन्त्र्यं। मम किमपि स्वातन्त्र्यं नास्ति इत्यत्र एकः स्वातन्त्र्यरसः अस्ति। एतत् जानाति चेत् परिपूर्णं स्वातन्त्र्यं भवति। अहङ्कारस्य स्वातन्त्र्यं तत्र अस्थं गच्छति। भगवतः हस्ते जीवः उपकरणरूपेण भवति। तदा नित्यस्य उक्ताः शरीरिणः। एतत् शरीरं कस्य? शरीरिणः भगवतः। शरीरी कीदृशः इति अग्रिमपङ्क्तौ वदति, अनाशिनो अप्रमेयस्य शरीरिणः एषः देहः। अनाशी अप्रमेयः। कीदृशस्य शरीरिणः शरीरम्? अनाशिनः अप्रमेयस्य। अप्रमेयः अनाशी, नाशरहितः अनाशी, प्रमेयरहितः अप्रमेयः, मापनरहितः, यस्य मापनं कर्तुं न शक्यते सः अप्रमेयः। ईश्वरस्य शक्तौ यदि वयं विश्वासं कुर्मः तर्हि बहुविधाः लाभाः भवन्ति। सर्वे किं वदन्ति? ईश्वरे विश्वासः नास्ति इत्यतः सर्वः अपि मनुष्यः
नश्यति इति। ईश्वरः कः? सः कुत्र अस्ति? ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इति वदति भगवान्। ईश्वरः अस्माकम् अनुभवमण्डले हृदये नियन्ता इति स्थाने विद्यते। सः एव सारथिः। अस्माकं कृते सः सर्वं करोति। किन्तु वयं किं कुर्मः? प्रथम स्टेप् मध्ये एव तस्मिन् विश्वासं न कुर्मः। बुद्धौ विश्वासं कृत्वा एकैकं कार्यं नूतनतया आविष्कुर्वन्तः स्मः। मनुष्यस्यैव जीवनम् एकवारं पश्यतु। पक्षिणः वा भवन्तु, मृगाः वा भवन्तु, श्वस्तननिमित्तम् इति न किमपि सङ्गृह्णन्ति, किमपि कार्यार्थं दुःखं न कुर्वन्ति, तेपि जीवन्ति एव। परन्तु हृदये विद्यमानस्य नियन्तुः तस्य सर्वशक्तस्य सर्वविधः ईश्वरस्य शक्तौ विश्वासम् अकृत्वा बाह्येषु सर्वेषु वस्तुषु वयं विश्वासं कुर्वन्तः वञ्चिताः भवामः। एतदेव सकल दुःखस्यापि कारणम्। ईश्वरः अप्रमेयः, प्रमाणं कर्तुं मानं कर्तुम् अशक्यः, अप्रमेयः। अप्रमेय ज्ञानस्य ज्ञानाय अप्रमेय प्रज्ञायाः खनिः अस्ति, निधिः अस्ति सः। यः सर्वज्ञः, यः सर्ववित्। उपनिषद् वदति यस्यैष महिमा भुवि यस्य ज्ञानमयं तपः। मुण्डकोपनिषद् वदति इति उपनिषदा निरूप्यमाणः सः आत्मा एव ईश्वरः। ईश्वरः रक्षति इति यदा एकः उक्तवान् तदा रमणमहर्षि उक्तवान्, डू नाट् डेल्यूड् युवर्सेल्फ् by thinking about a God outside yourself. विनोदेन एवं वदन्ति, क्रिस्टियन् थियोलॉजी मध्ये एक टीम क्रिकेट क्रीडन् आसीत्। एकः बहुकालात् औट् भवति चेदपि अंपैर् सिग्नल् एव न करोति, औट् सिग्नल् औट् इति न वदति। बहुवारं बौलर् प्रयत्नं कृतवान्, ईश्वरः एषः औट् एव न ददाति, यत् किमपि भवतु सः एतदेव किल औट् इत्यस्य सूचनम्। अङ्गुलीम् उपरि करोति चेत् औट् इति अर्थः, न करोति एव सः। अन्ते सः एक उपायं कृतवान्, बौलर् आगत्य अंपैर् समीपं पृष्टवान्, ईश्वरः कुत्र अस्ति इति एक बाल् स्थापयित्वा सः एवं कृतवान्, उपरि अस्ति दर्शितवान्, तदा औट् इति। सर्वेषामपि विश्वासः स एव। ईश्वरः कुत्र इत्युक्ते सर्वे वयं कुत्र तत्र कुत्रापि हस्तं दर्शयामः, कुत्रचित् तस्मिन् आकाशमण्डले अस्माकं हृदयस्थाने यः बोधः अस्ति सः एव ईश्वरमपि अनुभवति, अस्माकं हृदये नियन्त्रयति। आचार्यः लक्ष्मणशर्मा इति फादर् आफ् नेचुरोपति इति बहु प्रसिद्धः। नेचुरोपति विषये तं ये जानन्ति तस्य टेक्स्ट् बुक् एव इदानीं नेचुरोपति छात्राणां प्रिस्क्रैब्ड् टेक्स्ट् बुक् सर्वत्र देशे इदानीमपि। तस्य अन्यम् एकं विषयं बहवः न जानन्ति, सः रमणमहर्षेः प्रमुखशिष्येषु अन्यतमः आसीत्। मुरुगनार् स्वामी, आचार्यः लक्ष्मणशर्मा, काव्यकण्ठगणपतिमुनिः, एते सर्वे महर्षेः प्रमुखपार्षदाः आसन्। आचार्यः लक्ष्मणशर्मा तमिळ् भाषायां यार् इति नाम्ना एव प्रसिद्धः रमणाश्रमे। आङ्ग्लभाषया हू इत्येव सः लिखति। एकदा सः स्वेन लिखितानि पुस्तकानि रमणमहर्षेः पुरतः स्थापितवान्। तत्र नाम लिखितं न आसीत्। तत्र कोऽपि पृष्टवान् किमर्थं नाम न लिखितम् इति। तदा रमणमहर्षि पृष्टवान्, हू हेस् रिटन् दिस् इति। अतः पुस्तके इतः परं हू इत्येव सः नाम कृतवान्। यार् इत्येव तमिळ् मध्ये तस्य नाम। आचार्य लक्ष्मणशर्मणः प्रसिद्धम् एकं नेचुरोपति पुस्तकम् अस्ति, द नेचुरल् लैफ् इति पुस्तके बहुषु भागेषु सः हृदये विद्यमानस्य अप्रमेयस्य ईश्वर वैभवस्य वर्णनं कुर्वन् वदति, तस्मिन् विश्वसिति चेत् सर्वे रोगाः शाम्यन्ति। तस्याम् अप्रमेय शक्तौ विश्वासः कर्तव्यः। मनुष्यं विहाय अन्ये सर्वे प्राणिनः तस्मिन् ईश्वर वैभवे विश्वस्य जीवन्ति। विश्वासः इति केवलं मानसिकः कश्चन विकारः न, नेचुरल् अस्ति। तस्य उदाहरणार्थं सः एकं वदति,
तस्य गृहस्य पुरतः किञ्चित् गृहमासीत्। तत्र कश्चन महिषः अतीव रुग्णः शयितः आसीत्। महिषः गोष्ठे बद्धः। वेटरिनरी वैद्यः आगत्य महिषं परिशील्य इंजेक्शन औषधं सर्वं यच्छन् अस्ति प्रतिदिनं, किन्तु महिषः वीक् एव जायमानः अस्ति। अन्ते सः वैद्यः लिखित्वा गत्वा उक्तवान्, इतः परं एषः महिषः न जीविष्यति, म्रियते इति सः लिखित्वा दत्तवान्। एतदनन्तरं लक्ष्मणशर्मा गत्वा तस्य समीपं पृच्छति, इदानीं पश्यतु, इदानीं वा भवन्तः मम वचनं शृण्वन्तु, एतावत् कालं भवन्तः स्वयं चिकित्सां कृतवन्तः, इतः परं मम वचनं शृणु, अस्तु भवान् वदतु इति। तं महिषं बन्धनात् मोचयित्वा गोष्ठात् बहिः प्रेषयतु इति उक्तवान्। तावदेव उक्तवान्, बन्धमोचनं कारयतु, गोष्ठात् बहिः प्रेषयतु। तेपि किं कृतवन्तः, महिषं बन्धनात् मोचितवन्तः। मन्दं मन्दं महिषः गोष्ठात् बहिरागतः, बहिः चलति, किमपि तृणं वा सस्यं वा चर्वति। दिनद्वयम् आतपे, सूर्यस्य आतपे स्थित्वा शयितः तत्रैव सः आसीत्। आतपं सम्यक् स्वीकृत्य स्थितः। तृतीयदिने मन्दं मन्दम् उत्थाय किञ्चित् जलं पीतवान् महिषः। जलं पीत्वा तृणभक्षणं 4-5 दिनेषु क्रमेण रिकवर् जातः। पिण्याकं खादितुम् आरब्धवान्, घासं खादति स्म। महिषः विनष्टं बलं प्राप्तवान्। तदा लक्ष्मणशर्मा महोदयः वदति, अस्माकम् अल्पा बुद्धिः कुत्र, तत् इन्फालिबल गाइड अंतरात्मनः शक्तिः कुत्र, तस्य शक्तिः कुत्र अस्ति, तस्य अप्रमेयस्य शक्तेः शरीरम् एतत्, तस्य स्वम् एतत् शरीरं, सः जानाति एतत् कथं चिकित्सनीयम् इति। परन्तु अस्माकं तत्र विश्वासः न भवति, तस्यां शक्तौ विश्वासः नास्ति इत्यतः एव डेवलपमेंट इति अस्माभिः उच्यमाना सा माया उत्पन्ना अस्ति। एतद् अहं वदामि चेत् अहं 15th सेञ्चुरी जनः भविष्यामि। भगवद्गीताम् उपनिषदं चापि इदानीं ये पाठयन्तः सन्ति ते मॉडर्न वर्ल्ड साइड मध्ये स्थित्वा एव एतत् सर्वं वदन्ति। हॉस्पिटल आवश्यकं, स्कूल आवश्यकं, तदा एव नाम यशः सर्वमपि लभ्यते। एतस्य सर्वस्य वयं किमपि विरोधे न स्मः, किन्तु इदानीं एतत् सर्वं यद् वदति तत्र कुत्रापि किमपि दोषः अस्ति। मैथ्स मध्ये एक स्टेप मध्ये कोऽपि दोषः अस्ति चेत् वयं चिन्तयामः कुत्र दोषः जातः, अन्तिमे आन्सर् मध्ये दोषः अस्ति, किं कारणं, मध्ये स्टेप मध्ये दोषः, कुत्र दोषः चिन्तनीयं। यदा कदापि अस्माभिः वयम् अप्रमेयस्य तस्य वैभवस्य ईश्वर शक्तेः एतत् सर्वं वयं गीतां पठित्वा वर्ड मीनिंग अप्रमेय कः धातुः एतत् सर्वं वयं जानीमः, किन्तु अस्माकं श्रद्धायाः प्रतिष्ठा, अस्माकं जीवनस्य एंकर नङ्गूरम् इति यद् वदति, एंकर अन्यत्र कुत्रचित् प्रतिष्ठितम् अस्ति इत्यतः तस्य अप्रमेयस्य महिमानं वयं न जानीमः। मुखतः सर्वं वदामः, किन्तु श्रद्धा प्रतिष्ठिता अन्यत्र अस्ति। ये ईश्वरस्य वैभवम् आश्रित्य जीवनं कुर्वन्ति तेषां सर्वे रोगाः अपगताः भवन्ति इत्येव वयं पश्यामः। सः ईश्वरः अस्माकम् अन्तः अस्ति। सः यद् वदति, सः यथा वदति तथा वयं कुर्मः। जलं पिबतु इति वदति चेत् जलं पिबामः। इदानीं किञ्चित् अस्माकमेव जिह्वा बहुधा वदति खलु, अद्य किञ्चित् तिक्तं खादामि चेत् सम्यक् भवति, तिक्तं खादतु। अद्य किञ्चित् मधुरं स्वीकरणीयम् इति इच्छा भवति, किञ्चित् मधुरं स्वीकरोतु।
शुगर् वैद्यान् गत्वा पृच्छति चेत् किमपि न इति वदन्ति, सर्वं जनरलैस् कुर्वन्ति। तेषां दोषारोपणं न, तत्र गत्वा पतामः चेत् सर्वम् अनुसरणीयं। किं श्रोतुम् इच्छति, कस्य वचनं श्रोतुम् इच्छति? अप्रमेयशक्तेः वचनम् अत्र अन्तस्तात् वदन् अस्ति, वचनं वदत् अस्ति। बहिः विद्यमानस्य उपरि वयं विश्वासं कृत्वा अस्माकं जीवनस्य प्रग्रहं कडिवाळं तेभ्यः दत्वा वयम् अस्माकं जीवनं चालयन्तः स्मः चेत् तारुमारा एव भवति अस्माकं जीवनम्। आडम्बर अलङ्गोल जीवनम् इति वदन्ति, तादृशं भविष्यति अस्माकं। कारणम् अस्माकं नियन्त्रणे नास्ति अस्माकं जीवनम्, अन्य कस्यचित् नियन्त्रणे सर्वं प्रचलति, अतः तत् तादृशमेव भवति। इदानीं गुरुवायूरप्पन् आश्रयेण अहं गुरुवायूर्गतः इति कारणेन मम रोगः अपगतः इति वदामः, परन्तु गुरुवायूरप्पन् कुत्र अस्ति? गुरुवायूरे न, प्रकृतौ। तस्य अर्थः इत्युक्ते श्वः आरभ्य सर्वे केवलं शाकं खादन्तु, इदानीं तादृशम् आरम्भं कुर्वन्तु, तादृशमपि न, एक्स्ट्रीम् न गच्छामः। प्रकृतिजीवनम् इत्युक्ते कः अर्थः? जीवनम् इति अर्थः। इदानीं वयं जीवनं कुर्वन्तः न स्मः, वयं कूर्दनं कुर्वन्तः स्मः। इदानीं पश्यतु, गृहात् बहिः पादं स्थापयति चेत् पञ्चभूतसम्पर्कः भवति, वदन्ति खलु, गृहात् बहिः पादं स्थापयतु, सूर्यातापः, वायुः, जलं, पृथिवी, आकाशः, इतोपि अन्यत् किम् आवश्यकम्? एतत् सर्वं केवलं पञ्चभूतं न, एतत् सर्वम् अस्मान् रक्षति इति भावेन वयं यदि पादं बहिः स्थापयामः तदा तस्य हस्ते वयं शिशवः। किन्तु इदानीं गृहात् बहिः पादं स्थापयति चेत् पुरतः विद्यमान गृहस्य क्षीर कवर् उपरि एव वयं पादं स्थापयामः, तादृशं वयं जीवन्तः स्मः, फ्लाट्स् मध्ये जीवन्तः स्मः। तात्पर्यं किं? प्रकृतेः सर्वस्याः नियन्त्ररूपेण विद्यमाना शक्तिः अस्माकम् अन्तः अस्ति। एतत् शरीरं तस्याः शक्तेः एव अधीनम् इति भगवान् कृष्णः अस्मिन् श्लोके वदति। एतत् शरीरं भवतः न, भवतः इत्युक्ते भवतः अहङ्कारस्य सोत्तु न एतत् शरीरम्, अवगतं वा? एतत् शरीरं व्यक्तिबोधस्य सोत्तु न, अतएव व्यक्तिबोधः किमपि किमपि कृत्वा पश्यति, अस्य शरीरस्य कंट्रोल प्राप्तुमेव व्यक्तिबोधः न शक्नोति। अहङ्कारस्य स्वं नास्ति एतत् शरीरं, पुनः कस्य? अनाशिनः अप्रमेयस्य तस्य स्वामिनः अस्ति इदं स्वं, तस्य चैतन्यस्य इन्स्ट्रुमेण्ट् एव एतत् शरीरम् इति जानाति चेत् चैतन्यस्य अधीनं भवति एतत् शरीरं। रिमोट् कंट्रोल अन्यत्र दत्वा पश्यति एकवारं। रिमोट् कंट्रोल इदानीं वयं कुत्र कुत्रचित् दद्मः, रिमोट् कंट्रोल तस्य नियन्तुः हस्ते दद्मः चेत् अस्माकं जीवनं कथं पुष्पितं विकसितं भवति इति वयं अनुभवामः। भाररहितम् एकम् आनन्दमयं जीवनं कर्तुं शक्नुमः। अतः तस्य चैतन्यस्य उपकरणम् एव एतत् शरीरम् इति जानाति चेत् चैतन्यस्य अधीनं भवति एतत् शरीरम्। चैतन्यं यथा इच्छति तथा अस्य शरीरस्य चलनं भवति। एतत् सर्वम् उक्त्वा भगवान् अर्जुनं किं वदति इत्युक्ते, तस्मात् युध्यस्व भारत। हे अर्जुन, एतत् शरीरं भवदीयं न, त्वम् अहङ्कारः। इदानीं कः वदन् अस्ति? भगवान् ईश्वरः कृष्णः। कृष्णः व्यक्तिः न, आत्मा। इदानीं सः निश्चितवान् अस्ति यत् एतस्य अर्जुनस्य शरीरम् उपयुज्य युद्धं कारणीयम् इति। तस्मात् युध्यस्व भारत। एकत्र रमण महर्षि वदति, यू हैव नो राइट टू रिनाउंस or retain. Your choice is bondage to you. उपेक्षां कर्तुं वा गृहीत्वा स्थातुं वा भवतः स्वातन्त्र्यं नास्ति। गीतायां कृष्णः अग्रे वक्ष्यति, यद् अहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवहारस्ते प्रकृतिस्त्वां नियोक्ष्यति। भगवान् वार्निंग दास्यति अर्जुनाय, भवतः प्रवृत्ति प्रेरणा कारुण्यं वा वैराग्यं वा इदानीं नास्ति, अहङ्कारः अस्ति। अहं कार्यस्य निश्चयं करोमि, योजनां करोमि, अहं जानामि एतत् सर्वं कथं करणीयम् इति, कस्यापि वचनं न शृणोमि,
इति एतत् कस्य नृत्यम् अहङ्कारस्य नृत्यम् सप्ताहद्वयपूर्वं वल्ली भगिनी एक प्रश्नं पृष्टवती ज्ञानविचारः कर्म मार्गस्य विरोधी वा वयम् इदानीं कर्म वा कुर्वन्तः स्मः रमणाश्रमे प्रतिदिनं प्रातःकाले ड्यूटी भवति रमण भगवान् अपि स्वयं 3 उत्थाय शाककर्तनं सर्वमपि करोति तदा मुरुगनार् इति तस्य भक्तः सः किमपि कर्तुं न जानाति अतीव सात्विकः सः बहु साधु किन्तु सः भगवता सह उपविश्य शाककर्तनं करोति स्म रमण भगवान् यदा शाककर्तनं करोति तावत् सुन्दरं शाककर्तनं करोति मुरुगनार् करोति चेत् एकमत्र एकं क्षिपति तत्र स्थापयति एतत् वदति रमण भगवान् तमिळ् मध्ये तम् एकम् उक्तवान् நீர் குடும்ப நடத்தினாப்புல இருக்குவோய் इति उक्तं भवान् यथा भवतः कुटुम्बं चालयन् अस्ति तादृशं भवान् शाककर्तनं कुर्वन् अस्ति इति तादृशं वयमपि कार्यं कुर्मः इति उक्त्वा कर्म योगं न कर्म द्रोहं कुर्मः कर्म रोगः भवति अस्माकं कर्म योगः भवेत् इत्युक्ते विचारः कर्तव्यः अन्येषां पीडनं न करणीयं वयं कार्यं कुर्मः चेत् किं भवति अन्येषां कदाचित् उपद्रवः भवति इदानीं केचन जनाः प्रातःकाले उत्तिष्ठन्ति इत्युक्त्वा अन्यान् पीडयन्ति लैट् ज्वालयति तद् करोति हा हू इति शब्दं करोति ढम् ढम् सर्वं पातयति समानमेव वयं संस्कृतकार्यमपि कुर्मः इत्युक्ते गृहे विद्यमानानाम् अन्येषां पीडनं ओह एषः संस्कृतकार्यं करोति मम जीवनस्य द्रोहः एतत् कदा ज्ञायते इत्युक्ते तत् ज्ञानेनैव वयं प्राप्तुं शक्नुमः एतत् ज्ञानं भगवद्गीता द्वारा एव वयं तदेव लक्ष्यम् अतः उपेक्षा करणीया ग्रहीतव्यम् इति आग्रहकर्ता कः इत्युक्ते अहङ्कारः अहङ्कारः एव खलु बन्धः अत एव सुम्मा इरु इति वदन्ति सुम्मा इरुत्तल् इत्युक्ते कः अर्थः अन्तः चैतन्यस्य प्रेसेन्स् मध्ये यद् भवितव्यं तत् भवति इति ज्ञात्वा प्रकृतौ स्वतन्त्रतया यदा सर्वं चलति तत्र मध्ये मध्ये किमर्थम् आगच्छति मध्ये अहमपि अस्मि अहमस्मि इति कुतः आगच्छति तस्मात् युध्यस्व भारत भगवान् वदति हे भारत जडम् एतत् शरीरं चैतन्यस्य इन्स्ट्रुमेण्ट् इति ज्ञात्वा स्वातन्त्र्येण युद्धं करोतु जडशरीरं जायते म्रियते कोऽपि तत् मरणरहितं कर्तुं न शक्नोति चिन्मयानन्दस्वामिनः गुरुः स्वामी तपोवनं तस्य अन्तिमकाले किञ्चित् अस्वस्थः आसीत् सः चिन्मयानन्द स्वामी अन्ये केचन शिष्याः च मिलित्वा स्वामिनः समीपं पृष्टवन्तः तपोवन महाराज समीपं स्वामीजी वयं भवन्तम् इदानीं जीप् यानेन ऋषिकेशे आसीत् उत्तरकाश्यां नयामः भवन्तं विमानेन यूएस् नयामः वयं चिटिकां कुर्मः भवतः चिकित्सा करणीया भवान् अस्माभिः सह आगच्छतु तदा स्वामीजी हसन् पृष्टवान् किं यूएस् मध्ये कोऽपि मरणं न प्राप्नोति चिकित्सार्थं भवान् मां नयति चिकित्सां करोमि इति किं तत्र गत्वा तत्र जीवन्तः जनाः केऽपि मरणं न प्राप्नुवन्ति वा एतावत् कालं स्वामीजी वदति परमसुखेन आनन्देन एतां हिमवद् विभूतिम् आस्वाद्य अहं जीवितवान् अत्र यमः मम कवाटस्य पुरतः बहुकालात् प्रतीक्षारतः अस्ति तम् आहूय सम्मानपूर्वकम् एतत् शरीरं तस्मै समर्पणीयं खलु एतावत् कालं किमपि डिस्टर्बेन्स् विना सौख्येन लोकमेव अनवतीर्य विस्मृत्य जीवितुं यमः मह्यम् अनुमतिं दत्तवान् खलु कृतज्ञतापूर्वकं शरीरं तस्मै अर्पणीयं खलु इतोपि अस्य शरीरस्य गृहीत्वा स्थापने कः अर्थः तदा इत्युक्तवान् स्वामीजी शरीरं यदा कदापि नश्यत्येव नाशाय सर्वविधाः अवसराः सन्ति नाशात् तस्य रक्षणं कर्तुं कोऽपि न शक्नोति तस्मात् अतः केचन जनाः कानिचित् कार्याणि पुनः पुनः उच्चारयन्तः भवन्ति श्रीकृष्ण भगवतः एकं वाक्यमेव
तस्मात् युध्यस्व भारत, तस्मात् योगी भवार्जुन, तस्मात् युद्धाय युज्यस्व, तस्मात् योगयुक्तो भवार्जुन। एवं सर्वं पुनः पुनः सः वदति। सा एव भगवतः श्रीकृष्णस्य संवाद रीतिः। अतः भगवान् वदति तस्मात् युध्यस्व भारत, अतः हे अर्जुन युद्धं करोतु इत्युक्त्वा अग्रिमश्लोके कठोपनिषदः एकं मन्त्रं भगवान् किञ्चित् इतस्ततः कृत्वा अग्रिमं श्लोकं वदति। 19 श्लोकं पश्यामः। य एनं वेत्ति हन्तारम् श्रीधर जी, य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम्, यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः, उभौ तौ न विजानीतः नायं हन्ति न हन्यते, नायं हन्ति न हन्यते। य एनं वेत्ति हन्तारम्, य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम्, यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः, उभौ तौ न विजानीतः नायं हन्ति न हन्यते, नायं हन्ति न हन्यते। हन्ता चेन्मन्यते हन्तुं, हतश्चेन्मन्यते हतम्, उभौ तौ न विजानीतः, नायं हन्ति न हन्यते इति उपनिषदः मन्त्रः। अत्र किं वदति? यः एनं वेत्ति हन्तारं, यः च एनं मन्यते हतम्, उभौ तौ न विजानीतः, न अयं हन्ति न हन्यते। यः यः जनः एनम् एतम् इति अधुना सूचितम् अविनाशिनम् आत्मानं हन्तारं वेत्ति, वधकर्ता इति चिन्तयति। एषः आत्मा वधकर्ता इति चिन्तयति। कः अत्र चिन्तयति? अर्जुनः चिन्तयति किल। यः पर्सनली अहं कर्ता इति मन्यते, यश्चैनं मन्यते हतं, यः एनम् आत्मानं हतं मन्यते, आत्मा हतः इति चिन्तयति। इत्युक्ते भीष्मद्रोणादयः सर्वे मया हन्तव्याः खलु इति। उभौ तौ न विजानीतः, तौ द्वौ अपि, उभौ इत्युक्ते द्वौ, तौ उभौ, उभौ द्वौ, तौ द्वौ न विजानीतः, न विजानाति न विजानीतः, द्विवचनम् अस्ति अत्र। विजानीतः, किं न विजानीतः? अयम् आत्मा न हन्ति न हन्यते इति च। संक्षेपेण वक्तव्यं चेत् एषः आत्मा कर्ता अपि नास्ति भोक्ता अपि नास्ति इत्यर्थः। आत्मा is neither a doer nor an enjoyer. कर्तृत्वं भोक्तृत्वं च न स्तः, तदुभयमपि आरोपितमेव इति भगवान् वदति। यः कश्चित् एषः आत्मा हन्ति इति तथा एषः आत्मा हन्यते इति चिन्तयति, सः बुद्धिरहितः इत्यर्थः। एषः आत्मा कदापि केनापि न विनाशं कर्तुं शक्यं वस्तु। हे अर्जुन, नायं हन्ति, कोऽपि एनं हन्तुमपि न शक्नोति। इत्युक्ते किमपि कर्म न करोति आत्मा इति अर्थः। इत्युक्ते अत्र सन्दर्भे हननम्, अत्र युद्धं प्रचलति इत्यतः भगवान् हननम् इति प्रयोगं करोति। वस्तुतया यथार्थतया अत्र हननं न,
अत्र कर्म एव सूचयति हननम् इति पदं कर्म इति सूचयति आत्मा किमपि न करोति अथवा आत्मा कस्यचित् कर्मणः फलमपि न प्राप्नोति आत्मा कर्ता वा न भोक्ता वा न एतत् रहस्यमेव ज्ञातव्यं रहस्यम् अस्ति किमपि कर्म विना अवस्थानम् एव आत्मनः स्वरूपम् अस्माकं स्वरूपम् शरीरं सर्वाणि कर्माणि कुर्वत् भवति सा प्रकृतिः शरीरतले सर्वदा कर्म प्रचलति मनसि कर्म प्रचलति कारणशरीरे अपि वासनाक्षय रूपं कर्म प्रचलति परन्तु स्वरूपे कोऽपि कर्मस्पर्शः नास्ति कर्म इत्युक्ते एव वस्तुतः स्पन्दनम् इति अर्थः आचार्यस्वामिनः ब्रह्मसूत्रभाष्ये कर्म इत्यस्य स्पन्दनम् इत्येव अर्थं कुर्वन्ति एकं लघु स्पन्दनम् अस्ति चेदपि तत्र कर्म भवति अत्र किमपि कर्म न चलति कर्तृत्वं भोक्तृत्वं किमपि नास्ति नायं हन्ति न हन्यते एतत् ज्ञानम् एकमेव कार्यमस्ति अन्यद् किमपि कार्यं नास्ति एतत् द्विविधरीत्या ज्ञायते अहं कः इति अन्विष्य पश्यामः चेत् अहम् इति अहङ्कारस्य अत्र स्थानमेव नास्ति इति वयं जानीमः विचारमार्गः सः तदा कर्तृत्वं भोक्तृत्वम् अपि नास्ति इति ज्ञायते द्वितीयः मार्गः शरणागतिमार्गः वयं यदा शरणागतिं कुर्मः भगवानेव सर्वं करोति इति भावः स्वीकृतः चेदपि अहं कर्ता न भोक्ता न इति भगवतः हस्ते यन्त्ररूपेण भवति आभ्यां द्वाभ्यां मार्गाभ्यां वयं एतत् साधयितुं शक्नुमः कर्तृत्वनाशः एव मुक्तिः अन्यत् किमपि न स एव समाधिः अहं करोमि इति भावं विना यः लोके व्यवहरन् भवेत् सः सदा समाधिस्थः एव तस्य व्यवहारः सर्वदा समाधौ एव अहं करोमि इति भावं विना कथं कर्तुं शक्यते अस्माकं प्रश्नः भवति इदानीं वयं श्वासोच्छ्वासं कुर्वन्तः स्मः किन्तु कदापि अहम् उपविश्य गणयामि वा एकवारं स्वीकरोमि एकवारं त्यजामि एकवारं श्वासं स्वीकरोमि ओ एकदिने अहं 5 लक्षवारं श्वास उदाहरणार्थं करोमि इति कोऽपि वदति चेत् सः तत् स्मरणेनैव श्रान्तः भवति तत् चलति श्वासोच्छ्वासः चलति अथवा प्रातःकाले इदानीं वर्गानन्तरं 10 इड्लीं खादति खादित्वा अनन्तरं मध्याह्ने पुनः 1 वादने बुभुक्षा भवति तन्मध्ये किं जातम् अत्र कोऽपि यन्त्रं किमपि अत्र भूत्वा सर्वं पक्वं करोति कः करोति यदि तदहं ड्यूटी इतः परम् अहं करोमि इति स्वीकरोमि चेत् कोऽपि इड्ली खादितुमेव सिद्धः न भवति एवम् अन्तः डर् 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 एक मिशिन् चलति एतत् सर्वमपि पक्वं कुर्वन् कश्चन अस्ति वयं किं कुर्मः वयम् इड्ली अत्र अन्तः प्रेषयामः तावत् तत्र कार्यं समाप्तं पुनः अन्यत् किमपि चलति श्वासं स्वीकुर्मः एवं बहूनि कर्माणि शरीरे रक्तं प्रवहति हृदयं स्पन्दते सर्वं कर्म चलति अकः करोति अहं वा कुर्वन् अस्मि सर्वं प्रचलति प्रकृतेः कार्यम् अहं चिन्तयामि कर्ताहमिति मन्यते अतः बहुकालं समाधिस्थः भूत्वापि ततः व्युत्थाने अहं कर्ता अहं भोक्ता इति अनुभवेत् तादृशस्य समाधिः समाधिरेव न तदा नायं हन्ति न हन्यते एतत् सर्वं इंटेलेक्चुअली क्लियर भवति चेदपि ज्ञाते वस्तुन्यपि बलवती वासना अनादिरेषा कर्ता भोक्ताप्यहमिति दृढा सास्य संसार हेतुः एवं यत्किमपि वदतु सर्वं समाप्य स्थूल शरीर सूक्ष्म शरीर विषये मम भाषणं कथम् आसीत् इति अहं पृच्छामि अथवा अद्य अहं कर्तृत्व भोक्तृत्व विषये यद् उक्तवान् तद्विषये भवान् किं चिन्तयति कथम् आसीत् इति अहं पृच्छामि न यद् अन्यथा न अहं केवलं फीड्बैक् ज्ञातुमेव पृच्छामि सम्यक् आसीत् वा भवतः अभिप्रायः कः आसीत् अवगमनम् अभवत् वा
अवगमनम् अभवत् चेत् तद् वीडियो मात्रं मम कृते किञ्चित् फार्वर्ड् करोतु इति अहम् एतद् अहं गत्वा न पृच्छामि चेदपि कोऽपि मम कृते वाट्सप् सन्देशं प्रेषयति अथवा दूरवाणीं कृत्वा बहु सम्यक् आसीत् इति वदति तदा अन्तरङ्गे एकः सन्तोषः अथवा कोऽपि अद्य न पृष्टवान् इति अन्तरङ्गे खेदः एतद् उभयमपि कर्तृत्वं भोक्तृत्वं स्वाभाविकतया सर्वत्र अस्माकं भवत्येव तदा ज्ञाते वस्तुन्यपि एतत् स्पष्टतया जानाति चेदपि सर्वम् अस्ति इति अवगच्छति चेदपि श्रुतिशतनिगमान्तशोधकान् अपि मोहयति शतशः उपनिषद्वाक्यानाम् अहं सम्यक् मननं कृतवान् कण्ठस्थीकरणं कृतवान् इति चेदपि मोहं कारयति अज्ञात्वा अहं कर्ता अहं भोक्ता इति भावः उपरि आगच्छति संसारहेतुश्च भवति स एव संसारः अपि भवति बहु दृढतया उपरि आगच्छति अहं कुर्वन् अस्मि एतत् सर्वमपि मम प्रयत्नः इदानीं कदाचित् अस्माकं मेलनानाम् अनन्तरं जनाः दूरवाणीं कुर्वन्ति अद्य मम अभिप्रायः कथम् आसीत् अहं यम् अभिप्रायम् उक्तवान् भवान् तद्विषये किं चिन्तयति लघु अभिप्रायं पञ्चवाक्यानि उक्तवान् तथापि तत्र अस्माकं कियत् कर्तृत्वम् अस्ति अथवा लघु लघु कार्याणि एवं सर्वेषु कार्येषु भवत्येव अहम् एकं लेखं लिखितवान् कथम् अस्ति अहं वर्गं चालयामि एतत् कथम् अस्ति अहं कुर्वन् अस्मि दृढः भावः प्रत्येककरण अनन्तरं कियत् अस्मान् एतत् बाधते तस्य अभावं वयं कथं वा साधयामः प्रत्यग्दृष्ट्या निवसता सापनेया प्रयत्नात् मुक्तिं प्राहुः तदिह मुनयो वासनात् तानवं यत् इति वदति मुक्तिः नाम का इत्युक्ते वासना तानवं वासनायाः तनूकरणं न्यूनीकरणं समग्रतया निर्मूलनमेव मुक्तिः एतत् सर्वमेव वासना एकैक कर्म अनन्तरं वासना आगच्छति पुनः कर्म समाप्तं पुनः वासना कर्तृत्वं भोक्तृत्वं च नश्येत् तदेव लक्ष्यं तत् साधयितुं पुनः पुनः प्रत्यग्दृष्टिः प्रत्यग्दृष्टिः नाम का प्रत्यग्दृष्टिः नाम का प्रत्यक् आत्मनि अहं कः मम स्वरूपं किम् अहम् इत्येतत् कुतः उदेति इति विचारः इदानीं कदा करणीयम् इत्युक्ते यदा वयं किमपि एक उत्तमं कार्यं कृतवन्तः तदा जनाः सर्वे किमपि प्रशंसन्ति तदा अन्तस्तात् एकम् आगच्छति तत्र विचारः कर्तव्यः यः आनन्दम् अनुभवति सः कः अथवा कोऽपि अस्मान् किमपि उक्तवान् कः अभिप्रायः भवता उक्तः किं भवान् वदति तर्जितवान् तदा अन्तस्तात् एकः अहङ्कारः वा कोपरूपेण आगच्छति तत् गृहीत्वा एकवारं विचारणीयं तदा एव तद् लभ्यते अन्यथा एतद् अहङ्कारं सर्वं सम्यक् अन्तः भवति तावदेव एतादृशसन्दर्भेषु एव बहिरागच्छति तस्य ग्रहणं कृत्वा विचारः कर्तव्यः अहम् इत्येतत् कुतः उदेति इति विचारः तदा अहम् इति लयं प्राप्नोति अहं भावं विना तिष्ठति अहंभावरहितस्थितिः एव साक्षात्कारस्थितिः सत्यास्थितिः नाहम् उदेति यत्र तच्चोदय स्थानगवेषणेन विना न नश्येत् यदि तन्न नश्येत् स्वात्मैक्यरूपा कथमस्तु निष्ठा भगवान् रमण महर्षि अद्भुततया स्पष्टतया सद्दर्शनम् इति ग्रन्थे पृच्छति सत्यास्थितिः का नाहम् उदेति यत्र तच्चोदय स्थानगवेषणेन पृच्छतु स्थानगवेषणेन चोदय तच्चोदनं विना तत् न नश्येत् यदि तत् न नश्येत् निष्ठा स्वात्मैक्यरूपा निष्ठा कथं सिद्ध्येत् इति पृच्छति बहु व्यक्ततया वदति आत्मसाक्षात्कारस्थितिः इत्युक्ते किं रूपा तमिळ् भाषायाम् इतोपि सुन्दरमस्ति मनोहरं निरूपणं करोति நான் உதியாது உள்ள நிலை நாம் அதுவாய் உள்ள நிலை நான் உதிக்கும் ஸ்தானம் அதை நாடாமல் நான் உதியா தன்னிழப்பை சார்வது எவன் इति पृच्छति एतस्य श्लोकस्य तमिळ् நான் உதியாது உள்ள நிலை நாம் அதுவாய் உள்ள நிலை
अहम् इति यदा एकं स्फुरणं न भवति सा स्थितिः का इत्युक्ते सा वदति नाम अदुवाय్ उள்ள निलै अद्भुत प्रयोगः ब्रह्म आत्मा ईश्वरः यत् सर्वं त्यक्त्वा अदुवाय్ उள்ள निलै इति वदति अद् तत् तत्त्वमसि इत्यत्र यद् तत् तदेव अद् अहंबोधस्य अनुदये वयं तत्पदार्थरूपेण एव स्मः यथा सुषुप्तौ निद्रायां वयं किं कुर्वन्तः आस्म तत्पदार्थरूपाः आस्म நான் உதியாதுள்ள நிலை நாம் அதுவாய் உள்ள நிலை நான் உதிக்கும் ஸ்தானமதை நாடாமல் इत्युक्ते तस्य स्थानस्य अन्वेषणं विना तस्य उपसर्पणं विना श्रद्धां करोति प्रोबिंग अप्रोचिंग நான் உதியா தன்னிழப்பை சாதிப்பது எவன் तन्निळप्पु इति प्रयोगः अस्ति अहङ्कारनाशः इत्यस्य तमिळ् मध्ये तन्निळप्पु अहम् इति अहङ्कारस्य अनुदये कर्तृत्व भोक्तृत्व अनुदय रहित स्थितेः प्राप्तिः भवेत् इत्युक्ते अहम् इत्येतत् कुतः उदेति इति अन्वेषणं करणीयमेव इति அதை சாராமல் தான் அதுவாம் தன்னிலையை சார்வது எவன் इति पृच्छत् तादृशम् अन्वेषणं नास्ति चेत् अहंकार अनुदय आत्मस्थितिं कथं प्राप्तुं शक्नोति शरणागतिः इत्युक्ते आत्मविचारस्य नामान्तरं तावदेव आत्मविचारे एषा अहङ्कृतिः इत्युक्ते कुतः उदेति इति शुद्धया बुद्ध्या श्रद्दधाति तदा तत् उदयं विना तिष्ठति शरणागतौ अपि किं करोति भगवतः पुरतः वयं नमस्कारं कुर्मः पूजां कुर्मः अथवा सद्गुरोः पुरतः वयम् अहङ्कारं विना तिष्ठामः तं सन्निधिं यदा वयम् अनुभवामः तदा ओ एषः अहङ्कारः तत्र न योग्यः एषः मनुष्यः बहिर्न आगच्छेत् इति वयं जागरूकाः भवामः अहम् इत्येतत् अनुदितमेव तिष्ठेत् इत्येतत् सन्दर्भे अपि वयम् आत्मविचारमेव कुर्मः परन्तु तत् सन्निधेः मुख्यत्वम् अस्ति इत्यतः शरणागतिः इत्युक्तं वस्तुतया उभयमपि समानमेव आत्मविचारः वा भवतु शरणागतिः वा भवतु स्थानद्वयेपि अन्तः विद्यमानं प्रोसेस् एकमेव अस्ति अहङ्कारः न उदितः चेत् कर्ता अपि न भोक्ता अपि न अहं कथं तर्हि प्रवृत्तिः कथं कर्माणि कुर्मः इत्युक्ते तत् प्रचलति कथं प्रचलति इति पृच्छति चेत् तदेव जीवन्मुक्तपुरुषाणां स्थितिः एव अद्भुतरीत्या तान् परितः वयं पश्यामः एतत् सर्वं प्रचलति परन्तु ते न जानन्ति एव कथं प्रचलति इति अद्भुतरीत्या कः करोति प्रकृतिः करोति नो चेदपि प्रकृतिः एव करोति अज्ञानवशात् एषः जीवः भारं वहति रमणमहर्षि एकं प्रसिद्धम् उदाहरणम् अहं रैल्याने एसी कंपार्ट्मेंट मध्ये टिकेट् बुकिंग कृत्वा आरूढवान् तत्र सुखेन मया शयनं किल करणीयं तत् त्यक्त्वा अहं किं करोमि पेटिकां स्वीकृत्य मम लगेज यदस्ति तत् स्वीकृत्य मम मस्तके स्थापयामि किं चिन्तयामि ट्रेन् बहु वहति खलु मम पेटिकाम् अहमेव वहामि मस्तके स्थापयति चेत् रैल्यानस्य किमपि साहाय्यं भवति वा वयमेव कष्टम् अनुभवामः सह यात्रिकान् अपि पीडयामः मस्तके चेदपि ट्रेन् याने अधः स्थापयति चेदपि रैल्यानमेव वहति खलु अक्बर् बीर्बल् समीपं कञ्चित् मूर्खम् आनयतु इति उक्तवान् कश्चन मार्गे गर्दभस्य उपरि उपविष्टः काष्ठभारं स्वस्य मस्तके वहन् उपविशति किमर्थं गर्दभस्य उपरि न स्थापयति इत्युक्ते मम गर्दभः वृद्धः जातः अतः तस्य भारः मास्तु इति तत्रैव पृष्ठतः उपविश्य सः भारं वहन् अस्ति उपविशति गर्दभस्य उपरि उभयमपि गर्दभेनैव ओढव्यं किन्तु मम भावः कः मम भारम् अहं वहामि तदा एतद् रमण भगवान् वदति अज्ञानमेव अज्ञानेन एव जीवः अकर्ता अहम् इति चिन्तयन् वृथा लोड् वहति एतत् अधः स्थापयति चेत् स्वतन्त्रता
कर्तृत्वभावं न्यूनीकर्तुमेव वस्तुतः वयम् अस्माकं कार्ये अपि किं कुर्मः कार्यविभजनम् इति वयं कुर्मः इदानीम् एकः कार्यक्रमः आसीत् अहं गतवान् तं कार्यक्रमं सा एका भगिनी एव सम्पूर्णं चालयन्ती आसीत् तस्याः कुटुम्बजनाः मिलित्वा अन्य कार्यकर्तारः सर्वे प्रेक्षकाः आसन् केऽपि तत्र कारणं सा न अनुमतिं ददाति किमपि कर्तुं कर्तृत्वभावः मूर्धन्यदशायाम् आसीत् कर्तृत्वम् इति भावः ईश्वरः सर्वनियन्ता तन्मध्ये प्रविश्य तत् करोमि एतत् करोमि आरंभे कथं भवति अहं करोमि इति चेत् उत्तमम् अहं करोमि इदानीं पश्यतु एककार्यारम्भसमये वयम् अहं करोमि इति चिन्तयामि चेत् समीचीनं भवति किन्तु अहं करोमि चेदेव उत्तमम् इति डिग्री पर्यन्तम् आगच्छति चेत् किञ्चित् डेञ्जर् एव स्वतन्त्रतया सन्तोषेण खलु भवितव्यम् एवं भवामः चेत् कार्यं सर्वं भवति वा इत्युक्ते चलति चेत् चलति नो चेदपि न भवति चेत् न भवति तावदेव वयम् अनुभवामः चेदेव वयम् एतत् ज्ञातुं शक्नुमः नो चेत् तत्सर्वं वयं न अवगन्तुं शक्नुमः कानिचित् कार्याणि अहं करोमि चेत् उत्तमं कानिचित् कार्याणि अहं न करोमि चेदेव उत्तमं सर्वम् अहं करोमि वर्गचालनम् अहं करोमि सम्पर्कम् अहं करोमि संयोजनम् अहं करोमि शिक्षणम् अहं करोमि परीक्षाचालनतः आरभ्य सर्वमपि अहं करोमि एतस्य सर्वस्य योजनाम् अहं करोमि किञ्चित् अनन्तरम् अहं यद् वदामि तद् भवन्तः कुर्वन्तः भवन्तु तद् पर्याप्तं तमिळ् मध्ये एकं वदति ओळक्किल किழக்கு மேற்கு ओळक् अस्ति लघु अस्ति तत्र किழக்கு மேற்கு इति पश्यति वा एवम् अस्माकं कार्यं लघु अस्ति तत्र अहं करोमि भवन्तः सर्वे शृण्वन्तु अहं पाठयामि भवन्तः सर्वे अनुसरन्तु भवान् कमपि वर्गं चालयति चेत् मम समीपं सूचनीयं नो चेत् भवन्तं न योजयामि किम् इत्युक्ते अस्माकं बुद्धिः बहु समस्यागरी अस्ति भागवते वदति द्विविधजनाः लोके सुखेन जीवन्ति के यच्च मूढतमो लोके यस्तु बुद्धेः परं गतः यः अत्यन्तं मूढः सः अपि सुखेन भवति यः बुद्धिम् अतिक्रान्तः सः अपि सौख्येन सुखेन जीवति कः क्लेशम् अनुभवति क्लिश्यति अन्तरितो जनः यः मध्ये अस्ति सः एव कष्टम् अनुभवति मध्ये विद्यमानः कथम् इत्युक्ते एक उक्तिः अस्ति गृहात् निर्गतः इतोपि गृहं न प्राप्त मातुः समीपं न प्राप्तवान् इति दशायाम् अस्ति केचन जनाः भवन्ति अस्मासु किमपि एकं कार्यं स्मूत्लि चलति चेत् तेषां कण्डूयनस्य आरम्भः प्रविश्य किं कुर्वन्ति किमपि काम्प्लिकेट् कृत्वा तत्र कन्फ्यूषन् भ्रमं कारयित्वा स्वयमपि पीडाम् अनुभवन्ति अन्यान् अपि पीडयन्ति तादृश जनेभ्यः किं ट्रीट्मेण्ट् इत्युक्ते चुप् मौनम् उपविशतु किञ्चित् कालं किमपि मा करोतु अन्यान् न पीडयतु भवतु सः अन्यविषयः अत्र भगवान् वदति अहं हन्ता अहं हतः इति यः विचारयति सः अज्ञानी अहं करोमि इति भावयुक्तः अज्ञानी एवमेव मम दुःखम् अभवत् मम सुखम् अभवत् मम बहु कष्टम् अभवत् अहम् अनुभोक्ता इति यः अस्ति सः अपि अज्ञानी दुःखं प्राप्तम् इत्युक्ते एकवारं विचार्य पश्यतु कस्य दुःखं कः दुःखम् अनुभवति इति अन्विष्य दर्शने दुःख अनुभवकर्ता इति जनः तत्र नास्त्येव अहङ्कारः एव अस्मान् वञ्चयति अहम् अनुभवामि मम दुःखं मम कष्टम् इति अस्य अहङ्कारस्य मूलान्वेषणं कुर्मः चेत् कोऽपि अनुभवः अस्माकं नास्ति इति अनुभवः भवति प्रकृतेः अनुभवान् वयं स्वकीयान् भावयामः अस्माकं यथार्थम् अनुभवं सच्चिदानन्दस्वरूपं विस्मृतवन्तः अपि प्रकृतेः अनुभवः एव सुखं प्रकृतेः अनुभवः एव दुःखं सीसन् इव एव तत् सः ऋतुः अस्माकं कारणेन इति वयं भावयामः चेत् कथं बाह्य ऋतुचर्या कारणेन यथा बाधिताः भवामः तथा आन्तरिक ऋतुभिः अपि वयं बाधिताः अतः बाधां विना भवितव्यं चेत् न मन्यते हतं हतः इत्यपि न विचारयति पर्सनली यदा भवति तदा अहं
अमुककारणेन अफेक्टेड इति भावयामः तथा मास्तु इति भगवान् बोधयति। एवम् अहं कर्ता अहं भोक्ता इति ये विचारयन्ति ते अज्ञानिनः इति उक्त्वा अग्रिमश्लोके पुनः नित्यात्मस्वरूपलक्षणस्य विवरणं करोति भगवान्। न जायते म्रियते वा कदाचित् न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचित् न अयं भूत्वा भविता वा न भूयः। कुत्रचित् नायं भूत्वा अभविता इत्यपि अस्ति। अजः नित्यः शाश्वतः अयं पुराणः न हन्यते हन्यमाने शरीरे इति पदच्छेदः। अहम् इति चैतन्य स्वरूपं सच्चिदानंद रूपम् इति च बोधपूर्वकं यः जानाति तस्य कृते शरीरस्य जनन मरणानि न सन्त्येव। तस्याम् अवस्थायां शरीरे जाते अहं जातः इति, शरीरे मृते अहं मृतः इति च, शरीरे परिणते स्वस्य परिणामः जायते इति च किमपि सः न जानाति। एतत् अनुभवस्य आद्यं लक्षणं। किम् इत्युक्ते अहं वार्धकं प्राप्नोमि इत्यपि तस्य ज्ञानं नास्ति। पुनः खलु मरणविषये वार्धकं मां बाधते इति वा परिणामाः जायमानाः सन्ति इति वा सः न जानाति। नो चेत् शरीरतले भूत्वा सर्वदा वयं कथं भवामः? शरीरप्रज्ञायुक्ताः एव भवामः। पश्यतु, केशाः पलिताः अथवा खल्वाडः जातः अथवा दन्तः अस्ति वा नास्ति वा, दन्तः पतितः वा, सर्वदा एषः एव विचारः भवति। सा श्रद्धा यदि बोधे अहमस्मि अहम् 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 इति स्फूर्तौ श्रद्धा यदि पतति तत् वस्तु जातमेव नास्ति इति ज्ञायते। स्वामी रामतीर्थः वदति, nobody in the world can ever convince Rama that he was ever born iti sa vadati. Bhakvibhihi suprayuktabhihi yuktiभिरपि कोऽपि रामं समाधातुं न शक्नोति यत् रामः जातः इति। स्वविषये सः राम इत्येव वदति, अहम् इति सः न वदति। तदा स्वरूपं कदापि न म्रियते इति शुकाचार्यः 7 दिनानि भागवतस्य उपदेशं कृत्वा परीक्षितं वदति, हे राजन्, परीक्षितः समीपं वदति, 7 दिनानि भवान् भागवतं श्रुतवान्, भागवत श्रवणस्य प्रयोजनं किम् इत्युक्ते त्वं तु राजन् मरिष्येति पशुबुद्धिमिमां जहि न जातस्त्वं प्रागभूतोऽद्य देहत्वं न नङ्क्ष्यति। अस्य न जायते म्रियते वा इति श्लोकस्य तात्पर्यमेव सः भागवत श्लोकः। हे राजन्, त्वं जातः इति एतां पशुबुद्धिं, पशुबुद्धिः इत्युक्ते देहः एव अहम् इति बुद्धिः पशुबुद्धिः। देहः अहम् इति भावयति चेत् देहः अस्ति, तदेकं फैक्ट् एव। तर्हि अहं जातः इति अर्थः भवति। हे राजन्, मरिष्ये इति पशुबुद्धिं, म्रिये अहम् इति अज्ञानं जहि, त्वं न मरिष्यसि। किमर्थं मरणं न भवति? जातं सर्वं म्रियते खलु इति पृष्टे जातं म्रियते, त्वं तु न जातः। जननानन्तरं मरणमपि तेन सम्भवति। सद्वस्तुनः जननं मरणं वा सम्भावितं नास्ति। असद्वस्तु जायते म्रियते च। परीक्षित असत्य धारणां न प्राप्नुयात् इत्येतदर्थं स्पष्टीकरोति शुकाचार्यः, व्यक्तं करोति। यथा अर्जुनस्य कृते भगवान् श्रीकृष्णः, एवं परीक्षितः कृते शुकाचार्यः। हे परीक्षित्, मां सर्पः दशेत् खलु? वदति,
शुकाचार्य वदति परीक्षित मम प्रस्थानानन्तरं सः आगच्छति कः आगच्छति तक्षकः लेलिहानं विशाननैः अग्निं निष्ठीवद्भिः जिह्वाभिः आगच्छति भवन्तं द्रष्टुम् आगच्छति पादस्य लेहनं करोति यदा पादे दशति कः सः तक्षकः तदा सः तक्षकः एषः लोकः अत्रत्यानि वस्तूनि च आत्मनः अभिन्नरूपाण्येव इति भवतः अनुभवः भवति कीदृश अनुग्रहं कृतवान् शुकाचार्यः यदा सः भवन्तं तक्षकः दशति तदा भवान् तादृशम् अनुभवं प्राप्नोति आत्मतः भिन्नः कश्चन सर्पः वा आत्मतः भिन्नः प्रपञ्चः वा आत्मतः भिन्नः अन्यत् वस्तु अस्ति इति न भात्येव अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन् आत्मानम् आत्मनि आधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विशाननैः न द्रक्ष्यसि शरीरञ्च विश्वञ्च पृथक् आत्मनः कीदृशी व्यक्ता वाक् अहं ब्रह्म अस्य अर्थं वयम् अग्रिमवर्गे पश्यामः अतीव सुन्दरः भागवत श्लोकः यथा अर्जुनं बोधितवान् तथैव परीक्षितमपि शुकाचार्यः बोधितवान् एतं श्लोकम् अनेन गीता श्लोकेन सह यदि वयं पश्यामः अद्भुतः अर्थः भाति अनुवर्तनम् अग्रे करिष्यामः अत्र वयं स्थगयामः ओम शान्ति शान्ति शान्तिः हरिः ओम तत्सत् श्रीरामकृष्णार्पणमस्तु धन्यवादः महोदय। यदि अस्माकं कोऽपि प्रश्नः वा संशयः वा यदि वर्तते चेत् तत्र हस्तस्य चिह्नम् अस्ति रैस् हैण्ड् इति तत् वयं क्लिक् कुर्मः तदा भवतां तत्र मैक् एनेबल् भवति तदा अन्म्यूट् कृत्वा प्रष्टुं शक्नुवन्ति। यदि संशयः वा प्रश्नः वा यदि वर्तते तर्हि कृपया रैस् हैण्ड् इति चिह्नम् अस्ति हस्तस्य तत् क्लिक् कुर्मः। साईलक्ष्मी भगिनी भवती अधुना भवत्याः प्रश्नं प्रष्टुं शक्नोति। साईलक्ष्मी भगिनी अनुराधा भगिनी अपि स्वप्रश्नं प्रष्टुं शक्नोति। अनुराधा भगिनी साईलक्ष्मी भगिनी अधुना भवन्तः स्वप्रश्नं प्रष्टुं शक्नुवन्ति। काचित् समस्या अस्ति इति मन्ये। तत्र sbgeetamritam@gmail.com इति अस्ति। यदि अत्र प्रष्टुं यदि काचित् समस्या अस्ति चेत् तत्रापि अस्माकं प्रश्नान् वयं तत्र प्रेषयितुं शक्नुमः। sbgeetamritam@gmail.com इति ईमेल् ऐडी अस्ति। तत्रापि वयम् अस्माकं प्रश्नं प्रेषयितुं शक्नुमः ईमेल् प्रति। यदि अन्यः कोऽपि प्रश्नः नास्ति चेत् वयम् अग्रे गच्छामः। सूचना अस्ति अस्माकं अधुना ये गीता पारायणं वर्गं स्वीकर्तुं ये अङ्गीकृतवन्तः अस्माकं सर्वेषामपि वाट्सप् गणः निर्मितः अस्ति। तत्र वयं ये अस्मत्सु ये वयं वर्गं पूर्वमेव चालयन्तः यदि भवामः तर्हि तत्र एकं गूगल् फार्म् प्रेषितमस्ति। तत्र अस्माकं वर्गविवरणानि पूरयामः। कति छात्राः आगच्छन्ति तत्र विवरणानि पूरयामः। एवं ये न आरब्धवन्तः वयं प्रायः अस्मिन् सप्ताहे अस्माकं वर्गाणाम् अथवा वर्गस्य निश्चयं कृत्वा तत् पूरयामः। यथाशीघ्रं वयम् अस्माकं गीता श्रीमद्भगवद्गीता पारायणवर्गस्य वयं निश्चयं कुर्मः। अस्माकं गृहस्य समीपे अस्माकं बान्धवाः सन्ति तेभ्यः वयं पारायणवर्गं वयं स्वीकर्तुं शक्नुमः। यदि
कोऽपि संशयः तत्र पारायणवर्गस्वीकरणार्थं यदि कोऽपि किमपि सहायम् अपेक्षितं चेत् तस्मिन् गणे एव सूचयितुं शक्नुमः अथवा sbgeetamrutam@gmail.com इति ईमेल् ऐडी प्रति वयं प्रेषयामः। यथाशीघ्रं वयम् अस्माकं वर्गस्य निश्चयं कृत्वा वयं सूचयामः। अधुना वयं वर्गस्य समाप्तिः शान्तिमन्त्रेण कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। वयम् अग्रिमबुधवासरे पुनः प्रातःकाले 6:30 मिलामः। धन्यवादः।